एषोऽति चपलो दैत्यान् बाल्यापि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिषत्तम। दैत्या नानाविधा दुष्टा साधुदेव द्रुमः खला। अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि। ध्याये सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे। त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम्। द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं। तुर्ये तु द्विभुजं श्रिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकशिखां पातु परमात्मा परात्परः। अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः। नयने बालचन्द्रस्तु गजास्योष्टपल्लवो। जिह्वां पातु गजक्रीडा चुम्बुकं गिरिजाश्रुतः। वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणो पाशपाणिस्तु नासिकां चितितार्ददः। गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः। स्कन्धो पातु गजस्कन्धः स्तने विघ्नविनाशनः। हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः। लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गजक्रीडो जानुजङ्घो उरु मङ्गलकीर्तिमान्। एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः। अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेशो विश्वव्यापी सदावतु। अनुक्तमपि यत् स्थानं धूम्रकेतु सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु। प्राच्यां रक्षतु बुद्धेश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमां पुत्रो नैऋत्यां तु गणेश्वरः। प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः। कौवेर्यां निधिपः पाया दीशान्या विषनन्दनः। दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत्। राक्षसासुरवेताल ग्रहभूतपिशाचतः। पाशाङ्कुशधरः पातु रजःसत्त्वमस्मृतिः। ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम्। वपुर्धनं च धान्यं च गृहं दाराश्रुतान् सखिम्। शर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा। कपिलो जानुकं पातु गजास्वानविकटोऽवतु। भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधे। न भयं जायते तस्य यक्षरक्षः पिशाचतः। त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत्। यात्राकाले पठेत् अस्तु निर्विघ्नेन फलं लभेत्। युद्धकाले पठेदस्तु विजयं चाप्नुयात् ध्रुवम्। मारणोच्चाटनाकर्ष स्तम्भं मोहनकर्मणि।
सप्तवारं जपेद्येत नानामेकविंशतिः तत्त्वफलमवाप्नोति साधको नात्र संशयः। एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्ध्यं च मोचयोत्। राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिस्वसभां जयेत्। इदं गणेशकवचं कश्यपेन सवीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये। मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। अनेनास्य कृता रक्षा न बाधाश्च भवेद्व्याचिता राक्षसासुरवेताल दैत्यदानवसम्भवाः। एषोऽति चपलो दैत्यान् बाल्यापि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिसत्तमा। दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खला अतोऽस्य कंठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि। ध्याये सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम्। द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं श्रिताङ्गरुचिरं सर्वार्थदं सर्वदा। विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः। ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजास्योष्टपल्लवो। जिह्वां पातु गजक्रीड चुम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः। श्रवणो पाशपाणिस्तु नासिकां चितितार्ददः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः। स्कन्धो पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान्। धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः। गजक्रीडो जानुजङ्घो उरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु। क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः। सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतु सदावतु। आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धेश आग्नेयां सिद्धिदायकः। दक्षिणस्यामुमां पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः। कौवेर्यां निधिपः पाया दीशान्या विषनन्दनः दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत्। राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु
रजःसत्त्वमस्मृतिः ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहं दाराश्रुतान् सखिं शर्वायुधधरा पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकम्पातु गजास्वानविकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधे न भयं जायते तस्य यक्षरक्षापिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत् अस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेदस्तु विजयं चाप्नुयात् ध्रुवं मारणोच्चाटनाकर्ष स्तम्भं मोहनकर्मणि सप्तवारं जपेद्येत नानामेकविंशतिः तत्त्वफलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेतावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्ध्यं च मोचयोत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिस्वसभां जयेत् इदं गणेशकवचं कश्यपेन सवीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेद्व्याचिता राक्षसासुरवेताल दैत्यदानवसम्भवाः एषोऽति चपलो दैत्यान् बाल्यापि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिषत्तमा दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खला अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि ध्याये सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदं द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं श्रिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजासस्तोष्टपल्लवो जिह्वां पातु गजक्रीडा चुम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणोपाशपाणिस्तु नासिकां चितितार्ददः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धो पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो उरु मङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु
पाणि आशा प्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापेशदावतु अनुक्तमपि यत् स्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धेश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमां पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः कौवेर्यां निधिपः पाय दीशान्या विषनन्दनः दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजःसत्त्वमस्मृतिः ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलम् वपुर्धनं च धान्यं च गृहं दाराश्रुतान् सखिं शर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जानुकं पातु गजास्वानविकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधे न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत् अस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेदस्तु विजयं चाप्नुयात् ध्रुवं मारणोच्चाटनाकर्ष स्तम्भं मोहनकर्मणि सप्तवारं जपेद्येत नानामेकविंशतिः तत्त्वफलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेत् तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्ध्यं च मोचयोत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिस्वसभां जयेत् इदं गणेशकवचं कश्यपेन सवीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधाश्च भवेद्व्याचिता राक्षसासुरवेताल दैत्यदानवसम्भवाः एषोऽति चपलो दैत्यान् बाल्यापि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिषत्तमा दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खला अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि ध्याये सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं श्रिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु
गजाशश्चोष्टपल्लवो जिह्वां पातु गजक्रीड चुम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणो पाशपाणिस्तु नासिकां चितितार्ददः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धो पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो उरुमङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धेश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमां पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः कौवेर्यां निधिपः पाय दीशान्या विषनन्दनः दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजःसत्त्वमस्मृतिः ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहं दाराश्रुतान् सखिं शर्वायुधधरः पौत्रान् मयूरेशोऽवतात् सदा कपिलो जानुकं पातु गजास्वानविकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधे न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत् अस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेदस्तु विजयं चाप्नुयात् ध्रुवं मारणोच्चाटनाकर्ष स्तम्भं मोहनकर्मणि सप्तवारं जपेद्येत नानामेकविंशतिः तत्त्वफलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च पठेतावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्ध्यं च मोचयोत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिस्वसभां जयेत् इदं गणेशकवचं कश्यपेन सवीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेद्व्याचिता राक्षसासुरवेताल दैत्यदानवसम्भवाः एषोऽति चपलो दैत्यान् बाल्यापि नाशयत्यहो अग्रे किं कर्म कर्तेति न जाने मुनिषत्तमा
दैत्या नानाविधा दुष्टा साधुदेवद्रुमः खला अतोऽस्य कण्ठे किञ्चित्यं रक्षां सम्बद्धुमर्हसि ध्याये सिंहगतं विनायकममुं दिग्बाहुमाद्ये युगे त्रेतायां तु मयूरवाहनममुं षड्बाहुकं सिद्धिदम् द्वापरे तु गजाननं युगभुजं रक्ताङ्गरागं विभुं तुर्ये तु द्विभुजं श्रिताङ्गरुचिरं सर्वार्थदं सर्वदा विनायकशिखां पातु परमात्मा परात्परः अतिसुन्दरकायस्तु मस्तकं सुमहोत्कटः ललाटं कश्यपः पातु भ्रूयुगं तु महोदरः नयने बालचन्द्रस्तु गजासस्तोष्टपल्लवो जिह्वां पातु गजक्रीड चुम्बुकं गिरिजाश्रुतः वाचं विनायकः पातु दन्तान् रक्षतु दुर्मुखः श्रवणो पाशपाणिस्तु नासिकां चितितार्ददः गणेशस्तु मुखं पातु कण्ठं पातु गणाधिपः स्कन्धो पातु गजस्कन्धः स्तने विघ्नविनाशनः हृदयं गणनाथस्तु हेरम्बो जठरं महान् धराधरः पातु पार्श्वौ पृष्ठं विघ्नहरः शुभः लिङ्गं गुह्यं सदा पातु वक्रतुण्डो महाबलः गजक्रीडो जानुजङ्घो उरुमङ्गलकीर्तिमान् एकदन्तो महाबुद्धिः पादौ गुल्फौ सदावतु क्षिप्रप्रसादनो बाहु पाणि आशाप्रपूरकः अङ्गुलिश्च नखान् पातु पद्महस्तोरिनाशनः सर्वाङ्गानि मयूरेषु विश्वव्यापी सदावतु अनुक्तमपि यत् स्थानं धूम्रकेतु सदावतु आमोदस्त्वग्रतः पातु प्रमोदः पृष्ठतोऽवतु प्राच्यां रक्षतु बुद्धेश आग्नेयां सिद्धिदायकः दक्षिणस्यामुमां पुत्रो नैऋत्यां तु गणेश्वरः प्रतीच्यां विघ्नहर्ताभ्याद् वायव्यां गजकर्णकः कौवेर्यां निधिपः पाया दीशान्या विषनन्दनः दिवा व्यादेकदन्तस्तु रात्रौ सन्ध्यासु यः विघ्नहृत् राक्षसासुरवेताल ग्रहभूतपिशाचतः पाशाङ्कुशधरः पातु रजःसत्त्वमस्मृतिः ज्ञानं धर्मं च लक्ष्मी च लज्जां कीर्तिं तथा कुलं वपुर्धनं च धान्यं च गृहं दाराश्रुतान् सखिं शर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजास्वानविकटोऽवतु भूर्जपत्रे लिखित्वेदं यः कण्ठे धारयेत् सुधे न भयं जायते तस्य यक्षरक्षः पिशाचतः त्रिसन्ध्यं जपते यस्तु वज्रसारतनुर्भवेत् यात्राकाले पठेत् अस्तु निर्विघ्नेन फलं लभेत् युद्धकाले पठेदस्तु विजयं चाप्नुयात् ध्रुवं मारणोच्चाटनाकर्ष स्तम्भं मोहनकर्मणि सप्तवारं जपेद्येत नानामेकविंशतिः तत्त्वफलमवाप्नोति साधको नात्र संशयः एकविंशतिवारं च
पठेत्तावद्दिनानि यः कारागृहगतं सद्यो राज्ञा वन्ध्यं च मोचयोत् राजदर्शनवेलायां पठेदेतत्त्रिवारतः स राजानं वशं नीत्वा प्रकृतिस्वसभां जयेत् इदं गणेशकवचं कश्यपेन सवीरितं मुद्गलाय च तेनाथ माण्डव्याय महर्षये मह्यं स प्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम् अनेनास्य कृता रक्षा न बाधास्य भवेद्व्याचिता राक्षसासुरवेताल दैत्यदानवसम्भवाः